तुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। मे सखायः अहं कार्यक्रमस्यास्य उद्घोषिका समर्पयामि सर्वेभ्यः श्रोतृवृन्दकेभ्यः स्वनमनाञ्जलिम्। भवतां भवतीनां च आकाशवाण्याः श्रव्य संस्कृतपत्रिकायाः संस्कृतसाप्ताहिक्याः नूतने अस्मिन् अंके स्वागतम्। आयान्तु सरस्वतीं नमस्कृत्य कार्यक्रमस्य समारम्भं कुर्मः सुभाषितेन सह। तदिदं प्रस्तौति मम सहयोगी डॉक्टर रूपलाल शर्मा। बुद्धारो मत्सरग्रस्तः प्रभवः स्मयदूषिताः अवबोधोपहताश्चान्ये जीर्णमंगेषु भाषितम्। अर्थात जिन मनुष्यों में विषयों को समझने की शक्ति है वे ईर्ष्या द्वेष की भावना से ग्रस्त हैं। जिनमें प्रभुता या अधिकार केंद्रित है वे अहंकार से अभिभूत हैं। शेष सभी अज्ञान में निमग्न हैं। इसलिए तो मेरी अर्थात नीतिकार कहते हैं कि उनकी समस्त उपदेश पूर्ण सूक्तियां उनके भीतर ही पड़ी पड़ी जीर्ण हुई जा रही हैं। अर्थात उनका प्रभाव संपूर्ण रूप से सबके ऊपर देखने को नहीं मिल पा रहा है। मित्राणि, साम्प्रतं च प्रसंग प्रभागस्य कालो विद्यते। लालित्य परिभूषित रागेन भगवतः शंखपाणेः गुण संकीर्तनं शिव पंचाक्षर स्तोत्रेण आचरति श्री नरेंद्र दत्त सेमवालः। नागेन्द्रहाराय त्रिलोचनाय अस्मांगरागाय महेश्वराय नागेन्द्रहाराय त्रिलोचनाय अस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय। नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय। नमः शिवाय नमः शिवाय नमः शिवाय। ओम नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय। ओम नमः शिवाय। मंदाकिनी सलिल चंदन चर्चिताय नंदीश्वर प्रमथनाथ महेश्वराय मंदार पुष्प बहु पुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय। नमः शिवाय नमः शिवाय नमः शिवाय। ओम नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय। ओम नमः शिवाय।
प्रियाः श्रोतारः, कालः समागतः वार्ता प्रभागस्य, यस्यां राष्ट्रियान्ताराष्ट्रिय वार्तानां समावेशः भवति। तावत् श्रूयन्ताम् साप्ताहिकी वार्ताम्। भीषण सामुद्रिक झञ्झावातस्य विपर्ज्वाय इत्यस्य गुजरात राज्यस्य सौराष्ट्र कच्छ तटीय जनपदयोः सम्प्राप्तस्य सूचना अधिगता। राजस्थानस्य बहुषु जनपदेषु भीषण वृष्टेः सम्भावनाभिव्यक्ता। देशे कृष्णांगारस्य आहत्य भण्डारणं वर्षात्मकीय आधारे 44% वृद्धिं समेत्य 10,100 मिलियन टन मितं सञ्जातम्। निर्वाचन आयोगेन आगामि राजस्थान विधानसभीय निर्वाचनानां सज्जा समीक्षिता। राष्ट्रपतिः द्रौपदी मुर्मुः हैदराबाद तेलंगाना राज्ययोः 2 दिवसीया यात्रा विहिता। भारतदेशः व्यापार ज्ञान प्रविधि हस्तान्तरण क्षेत्रेषु अफ्रीकी देशैः साकं सम्बन्धाः सुदृढयितुं प्रतिबद्धः इति प्रतिपादितं केन्द्रीय वाणिज्योद्योग मन्त्रिणा पीयूष गोयलेन। अयि मे मनोज्ञाः सत्सङ्गतिः कथय किं न करोति पुंसामिति नीतिं स्मरन्तः वयं प्रति कार्यक्रमं विदुषां सान्निध्यं परिकल्प्यमानाः कञ्चित् अस्माकं मार्गदर्शकं महनीयं विपश्चितं निमन्त्रयामः। सन्दर्भेऽस्मिन् अस्माकं प्रार्थनाः उररीकृत्य समक्षमस्माकम् उपतिष्ठते आचार्यः पण्डित प्रवरः श्री सूर्यकान्त पाण्डेय महोदयः। इमे विद्वांसः लोकसभायां राजभाषाधिकारिणः विद्यन्ते। आयान्तु एतैः साकं सम्मिल्य अस्माकं ज्ञान वैभवं विकासं नयामः। नमो नमः। साप्ताहिक्याः ज्ञान विज्ञान प्रभागे सर्वेषां श्रोतृवर्याणां हार्दिकम् अभिनन्दनम्। मित्राणि, यथा भवन्तः जानन्ति यत् एतस्मिन् प्रभागे ज्ञान विज्ञान कला संस्कृति संरक्षकाः विद्वांसः अतिथयः स्वीय ज्ञान गंगा प्रवाहेण अस्मान् अनुरञ्जयन्ति। एतस्मिन् क्रमे आकाशवाण्याम् अद्य अस्माभिः सह संवादाय समुपस्थिताः सन्ति लोकसभा सचिवालये सह निदेशकाः श्रीमन्तः सूर्यकान्त पाण्डेय वर्यः। पाण्डेय महाभागानां हर्षातिरेकाभिनन्दनवचोभिः आकाशवाणी पक्षतः अहं सुरेश चन्द्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च करोमि। प्रथमतः सर्वान् श्रेयान् संस्कृतानुरागिणः नमस्करोमि। आकाशवाणीं प्रति तत्र कार्यकर्तॄन् प्रति संस्कृतसेविनः प्रति आभारं ज्ञापयामि। मान्यवर्याः, साक्षात्कार प्रभागस्य प्रथमे अंशे प्रश्नः यत् यथा भवद्भिः सचिवालये लोकसभायां भाषान्तर अनुवादक रूपेण कार्यं कृतम्, अतः प्रश्नः यत् युगपत् भाषान्तरणं किं भवति, एतत् केन प्रकारेण सम्भवति, अथ किमर्थं च क्रियते इत्येतद् विषये अस्माकं श्रोतारः ज्ञातुमिच्छामः। युगपत् भाषान्तरणं प्रथम दृष्ट्या आश्चर्यजनकं भवति। कथं भाषणस्य श्रवणं, तस्य भाषान्तरणं तथा च भाषान्तरणस्य भाषणं तत्क्षणम् एव सम्भवति। यदा गतशताब्द्यां 7मे दशके एषा सेवा प्रारभत, तदा आश्चर्यचकितः तत्कालीनः प्रधानमन्त्री उक्तवान्, अस्मज्जनाः किम् एतत् कार्यं कर्तुं शक्यन्ते? विश्वविद्यालयेषु शैक्षिक संस्थानेषु युगपत् भाषान्तरणं न पाठ्यते। एतस्य प्रशिक्षणस्य व्यवस्था संस्थागतरूपेण अधुनापि न कृता। तथापि भाषाविदाः विद्वांसः स्वयमेव साधनया अभ्यासेन एतत् आश्चर्यजनकं कार्यं कर्तुं शक्यन्ते। अत्र उच्चस्तरीयस्य ध्यानस्य आवश्यकता भवति। उक्तस्य वाक्यस्य श्रवणं, तस्य मनसा भाषान्तरणं, तस्य तत्क्षणम् एव भाषणं क्रियते। पुनः एषः क्रमः चक्रीयरूपेण भाषणस्य समापनपर्यन्तं चलति। भारतं विविधतायाः देशः, बहुभाषाभाषी देशः। संविधानस्य 8म्याम् अनुसूच्यां 22 भाषाः अधिसूचिताः। संसदि संवैधानिक व्यवस्थान्तर्गतं हिन्दी भाषया आङ्ग्लभाषया वा कार्यं सम्पाद्यते। तथा च ये माननीयाः सदस्याः स्वमातृभाषया वक्तुम् इच्छन्ति, ते अध्यक्षमहोदयस्य अनुमत्या स्वमातृभाषया स्वभाषणं सम्पादयन्ति। तस्य प्रदत्तस्य भाषणस्य आङ्ग्लभाषायां हिन्दीभाषायां च तत्क्षणम् एव भाषान्तरणं क्रियते। एवं
ये माननीयाः सदस्याः क्षेत्रीयां भाषां न अवगच्छन्ति ते अपि आङ्ग्लभाषया हिन्दीभाषया वा तत् भाषणं शृण्वन्ति। बहु समीचीनं। पाण्डेयवर्याः सम्प्रति प्रश्नः यत् लोकसभायां किं संस्कृतवक्तारः श्रोतारः सन्ति तत्र संस्कृतभाषा विषये अस्माकं श्रोतॄन् कृपया ज्ञापयन्तु। संस्कृत भाषा सर्वासाम् आर्यभाषाणां जननी। अन्यासु भारतीयभाषासु संस्कृतस्य प्रभावः निर्विवादः। अनेकाः माननीयाः सदस्याः संस्कृतभाषया शपथग्रहणम् अकुर्वन्। संस्कृतोक्तीनां श्लोकानाम् उद्धरणं सामान्यरूपेण आगच्छति। कतिपयाः माननीयाः सदस्याः लोकसभायां राज्यसभायां च संस्कृतेन उक्तवन्तः। अधुना संस्कृतं जनभाषा न अस्ति, तथापि यदा यत् किञ्चिदपि संस्कृतेन उक्तं तत् सम्मानपूर्वकं जनाः शृण्वन्ति। मान्यवर्याः संवादप्रभागस्य एतस्य अन्तिमे चरणे प्रश्नः यत् संस्कृतभाषा कथं जनभाषा भवितुं शक्यते, संस्कृतभाषायाः प्रचाराय प्रसाराय किं करणीयं, कथं च युवजनाः संस्कृतमाध्यमेन वृत्त्यवसरान् प्राप्तुं शक्नुवन्ति, कृपया ज्ञापयन्तु। अत्यन्तः महत्वपूर्णः प्रश्नः। निर्विवादम् एतत् यत् संस्कृतम् अधुना केवलं शास्त्राणां भाषा न जनभाषा। संस्कृतं कथं जनभाषा भवेत् एतत् विचारणीयम्। वस्तुतः भाषायाः विकासः ह्रासः वा संस्कृतेः विकासेन ह्रासेन वा सह भवति। पुरा कंप्यूटर रेडियो इत्यादीनाम् अस्तित्वं नासीत्, अतः एते शब्दाः अपि न अभवन्। अधुना अस्मिन् युगे बहुभिः नवीनैः वस्तुभिः सह नवशब्दानाम् अपि विविधासु भाषासु आविष्कारम् अभवत्। अतः संस्कृतभाषायां तेषां शब्दानाम् अपि आमेलनं भवेत्। आधुनिकाः विषयाः संस्कृतमाध्यमेन पाठनीयाः। गुरुकुलानाम् आधुनिकीकरणम् अपि आवश्यकम्। तत्र आङ्ग्लभाषायाः अध्ययनं भवेत्। तत्र नवीनानां पद्धतीनां शैक्षणिक प्रविधिषु समावेशः अपेक्षितः। केवलं ग्रन्थानां कण्ठस्थकरणं न पर्याप्तम्। तेन सह स्वविचारान् प्रकाशयितुं छात्राः प्रेरिताः भवन्तु। व्याकरणेतराः छात्राः तेषां कृते अनुप्रयुक्तं व्याकरणं निर्धारितं भवेत्। शिक्षणेतराणां कार्यक्रमाणां विस्तारं करणीयम्। संस्कृतमाध्यमेन यानि अपि पत्रपत्रकाणि प्रकाशितानि तेषु आधुनिकाः विषयाः समाविष्टाः भवन्तु। आकाशवाण्या दूरदर्शनमाध्यमेन अधिकानां सुरुचिपूर्णानां कार्यक्रमाणाम् अपि प्रसारणं वर्धयतु। पाण्डेय महोदयाः भवद्भिः संस्कृतभाषामवलम्ब्य प्रतिपादितैः वचोभिः वयम् अनुरञ्जिताः धन्याः। एतस्मै संवादाय भवद्भिः स्वीयः बहुमूल्यसमयः कल्पितः। तदर्थम् आकाशवाणी पक्षतः पौनः पुन्येन भवद्भ्यः हार्दाः धन्यवादाः, सादरं प्रणामाः। अहम् अत्र आहूतः। एतत् मम प्रसन्नतायाः विषयः। अस्मिन् कार्यक्रमे संलग्नान् सर्वान् श्रेयान् संस्कृतसेविनः प्रगल्भान् श्रोत्रीन् च प्रति धन्यवादान् ज्ञापयामि। नमो नमः, प्रणमामि। जयतु संस्कृतम्, जयतु भारतम्। यथा पूर्वम् इयं महापुरुषसन्निधिः अवश्यमेव अभ्युदयकारिणी भवति इति आशास्महे। कालोऽयं दिग्दर्शन प्रभागस्य विद्यते। भवादृशैः संस्कृतसेवकैः संस्कृतजनन्याः सर्वतो विकासाय विश्वमण्डले यत्र क्वचिदपि समायोजिताः समुदाहरणीयाः कार्यक्रमाः अत्र अनुद्यन्ते, यस्मात् समेषामपि गीर्वाणवाण्याः उत्साहः समेधते। तर्हि आयान्तु, शृण्वः तावत्। केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरेण उत्तर प्रदेश संस्कृत विभागस्य अयोध्या शोध संस्थानेन च जून मासस्य 11-12 च दिने राष्ट्रिया संगोष्ठी समायोजिता। अस्यां संगोष्ठ्यां लोकपरम्परासु श्रीरामः इति विषये चर्चा अभवत्। बुधवासरे जून मासस्य 21 दिने नवमः अन्ताराष्ट्रिय योग दिवसः सम्पूर्ण जगति आमानयिष्यते। एतदर्थं सर्वत्र योग विषयकाः कार्यक्रमाः इदानीम् आयोज्यन्ते। प्रियाः बालाः, अत्र इदम् अवश्यमेव अवधेयं यत् अस्मिन् कार्यक्रमे बालोचिताः सन्दर्भाश्चापि बालानां बोधाय, संस्कृतशिक्षणाय, प्रेरणाय च सन्ति समावेशिताः।
तर्हि आस्वादयन्तु भवन्तः एका बालकथा। तदिदं प्रस्तौति मम सहयोगिनी डॉक्टर साधना शर्मा। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति सिंहः वृषभाश्च। एकदा 3 वृषभाः परस्परं मित्राणि आसन्। ते एकत्र मिलित्वा वसन्तः, चरन्तः, क्रीडन्तः आसन्। तस्मिन् क्षेत्रे एव एकः सिंहः अपि आसीत्। सः सिंहः बहुवारं वृषभाणाम् उपरि आक्रमणम् अकरोत्, किन्तु ते वृषभाः अपि मिलित्वा प्रत्याक्रमणं कुर्वन्ति स्म, येन सिंहः वारं वारं पलायनं करोति स्म। इदानीं सिंहः एकम् उपायं विचार्य एताः वार्ताः क्षेत्रे प्रसारितवान् यत् तेषु वृषभेषु एकः वृषभः अस्ति यः मित्रे वञ्चयति। अनेन वृषभस्य मनसि सन्देहः प्राविशत्। इदानीं तेषु वैमत्यं जातम्। इदानीं ते मिलित्वा वसनं, चरणं, क्रीडनं न कुर्वन्तः आसन्। ते पृथक् पृथक् जाताः। केषुचित् मासेषु पृथक् पृथक् जायमानान् वृषभान् मारयित्वा सिंहः खादितवान्। वस्तुतः बालाः ते पृथक् भूत्वा एव मृताः। अतः एकतायां बलम् अस्ति। प्रियाः श्रोतारः, इदानीम् ऐक्यभावद्योतकम् एकं भारतं श्रेष्ठं भारतम् इति प्रभागविशिष्टं कर्णगोचरीकर्तुम् अग्रेसरामः, यत्र हिन्दी, संस्कृत, राजस्थानी भाषासु 5 वाक्यानि शिक्षयति मुदिता वेतालः। प्रथमं वाक्यमस्ति आयुर्वेदः प्राचीनतमा भारतीया चिकित्सा पद्धतिः विद्यते। पहला वाक्य है आयुर्वेद प्राचीनतम भारतीय चिकित्सा पद्धति है। राजस्थानी में आयुर्वेद भारतरी पुरानी चिकित्सा पद्धति है। द्वितीयं वाक्यमस्ति आचार्यौ चरक सुश्रुतौ प्रसिद्धौ आयुर्वेद वैद्यौ आस्ताम्। दूसरा वाक्य है आचार्य चरक और सुश्रुत आयुर्वेद के प्रसिद्ध वैद्य थे। राजस्थानी में इनरा प्रसिद्ध वैद्य आचार्य चरक और सुश्रुत हा। तृतीयं वाक्यमस्ति आचार्यः सुश्रुतः शल्य चिकित्सायाः प्रवर्तको विद्यते। तीसरा वाक्य है आचार्य सुश्रुत शल्य चिकित्सा के जनक कहलाते हैं। राजस्थानी में आचार्य सुश्रुत शल्य चिकित्सारा जनकः। चतुर्थं वाक्यमस्ति आचार्यः चरकः औषधानां विशेषज्ञः आसीत्। चौथा वाक्य है आचार्य चरक औषधियों के ज्ञाता थे। राजस्थानी में आचार्य चरक औषधियोरा ज्ञाताः। पंचमं वाक्यमस्ति एतयोः आचार्ययोः चिकित्सा पद्धतयः अधुनापि प्रासंगिक्यः सन्ति। पांचवा वाक्य है दोनों आचार्यों की चिकित्सा पद्धति आज भी प्रासंगिक है। राजस्थानी में दोई आचार्योरी चिकित्सा पद्धति आज तोई प्रासंगिक है। धन्यवादाः। अयि संस्कृतानुरागिणः ज्ञानवयोवृद्धाः सुधीयः श्रोतारः, सम्प्रति आन्वीक्षिकी प्रभागे वर्तमान सप्ताहे घटिताः अविस्मरणीयाः इतिहासगताः वृत्तान्ताः सविशेषं स्मर्यन्ते। श्रूयन्ताम्। जून मासस्य 16 दिनाङ्के आसीत् प्रसिद्धस्य रसायनज्ञस्य शिक्षकश्रेष्ठस्य श्री प्रफुल्लचन्द्ररायस्य पूर्णतिथिः। जून मासस्य 18 दिनाङ्के अस्ति प्रथम भारतीय स्वतन्त्रता संग्रामस्य वीराङ्गनायाः लक्ष्मीबाई इत्यस्याः पूर्णतिथिः। अस्मिन्नेव दिनाङ्के अस्ति स्वतन्त्रता सेनानिनः, शिक्षाविदः, राजनीतिज्ञश्च अनुग्रह नारायण सिंहस्य जन्मदिवसः। मे सखायः कार्यक्रममनुवर्त्यमानाः वयं चरम सन्दर्भे सम्प्राप्नुम। भवतां समेषां कृते अहं निधिझाः पुनरपि कार्तज्ञ सुमनसः प्रकटयन्ती प्रत्यग्रेण समुल्लासेन पुनः 7 वासरोत्तरं मेलनं भवितेति प्रतिजानती विरामं प्रार्थये। भवन्तः sanskritsaप्ताहिकी@gmail.com इत्यत्र स्वकीय विचारान् प्रकाशयितुम् अर्हन्ति। जयतु संस्कृतं, जयतु भारतम्।